हरिः ॐ नमस्ते रुद्रमन्यवतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वासन्तमया गिरिसन्ताभिचाकसीः जामिखुं गिरिसन्तहस्ते विवर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसि पुरुखञ्जगत शिवेन वचसा त्वा गिरिसा च वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंस सर्वाञ्जं भयः सर्वाच जातु धान्यो धराचिः परासुव असौ जस्ताम्रो अरुणौ तव भ्रुः सुमङ्गलः जे जैन गुं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैकागुं हेडईमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपादृसन्नदृसन्नुदार्जः दृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अतौ जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोराग्न्योर्जां जास्यते हस्तैखवः पराता भगवो वप विजयं धनो कपर्दिनो विशल्यो बाणवा उत अने सन्न्यस्य जायिखवा पुरुषनिखङ्गति जाते तिर्मे दुष्टमस्ते बभूवते धनुः तयास्मानुस्वतस्तमक्ष्म्या परिभुज परिते धन्वनो हेतिरस्मान् ऋणुक्तु विश्वतः अथौ जय खुदिस्वारे अस्मन्निधेतम् अवतत धनुष्टगुं सहस्राक्षसते खुदे निशीर्शल्यानामुखा शिवो नः सुमना भव नमस्तायुधाय नातताय विष्णवे वाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानोपधि पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोके तनये मान आयुखि मानो गोकुमानो असुरे खुरीरिखः मानो वीरानुद्रभामिनो वधीरविखमन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पस्नां पतये नमो नमः सस्मिञ्जरायत्कीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुषाय प्यादिने नानां पतये नमो नमो भवश्येते जगतां पतये नमो नमो रुद्राया ततायिने क्षेत्राणां पतये नमो नमः सूताया हन्ते वनानां पतये नमो नमो रोहिताय स्तवते वृक्षाणां पतये नमो नमो भुवन्तये वारिविष्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय दिव्यादिन आभ्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इमुदिमते तस्कराणां पतये नमो नमः श्रिकायभ्यो जिगागुंसद्भ्यो मुश्रितां पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीकिरे गिरिचराय कुलुञ्चानां पतये नमो नमः इकुमद्भ्यो धन्वायभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आभ्यादिनीभ्यो विविधन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रतिभ्यो अरतेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो मद्भ्यो अर्भकेभ्यश्च वो नमो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वविभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च वृद्धकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो। मीडुष्टमाय चेकुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्धाय च सवृदे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्राय च दिव्याय च नमः ऊर्म्याय च वसन्याय च नमो नादेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्व्याय च नमो जगन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो याम्याय च खेम्याय च नमः लोक्याय च वसान्याय च नमः ऊर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिसर्वाय च नमः आसुखेणाय च सुरथाय च नमः सूराय च ववेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेकुधिमते च नमस्तीक्ष्णे सवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो वीध्याय च तप्याय च नमो वेघ्याय च विद्युत्याय च नमो वर्घ्याय च वर्घ्याय च नमो वात्याय च रेज्ञाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः सस्प्याय च पेन्याय च नमः सिकत्याय च प्रवाजाय च नमः किगुंशिलाय च क्षणाय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमो वृद्ध्याय च गोष्ठ्याय च नमस्तल्प्याय च गेयाय च नमो हृदयाय च निवेक्याय च नमः काट्याय च वरेष्ठाय च नमः शुष्क्याय च हर्त्याय च नमः पागुंसभ्याय च रस्याय च नमो लोभ्याय चोलभ्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरुमाणाय च विघ्नते च नमः आकिदते च प्रकिदते च नमः एकुमद्भ्यो धनुष्कृभ्यश्च वो नमो नमो वः किरिकेभ्यो देवानां हृदयेभ्यो नमो विचिन्वत्केभ्यो नमो वीक्षणकेभ्यो नमः आनिर्हतेभ्यः द्रापे अन्धसस्वदे दरिद्रनीललोहित आसां प्रजानां वेषां पशूनां मा भेर्मान्द्रोमोचनः किञ्चना ममत इमा रुद्राय तवसे कपर्दिने चयद्वीराय प्रभरामहे मतिः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनोः शिवा विश्वाहा भेगजी शिवा ऋतस्य भेगजी तया नो मृडजीवसे परिणो रुद्रस्य हेतिर्वृणतु परिपेखस्य दुर्मतिरघायोः अवस्थिरामगवध्यस्तनुखवीढवशोकायतनयाय मृड मीढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभृदागहि विगिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो न्यमस्मिन्योपन्तुताः सहस्राणि सहस्रो बाहो तव हेतयः तासामीशानो भगवः पराचीनामुखाकृते असङ्ख्याता सहस्राणि ये रुद्रादिभूम्याम् तेकागुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधि तेकागुं सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः स्थितिकण्ठादिवगुं रुद्रा उपसृताः तेकागुं सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः स्थितिकण्ठाः सर्वा अधः क्षमाचराः तेकागुं सहस्रयोजने वदन्वानि तन्मसि ये वृक्षे कुशपिञ्जरा नीलग्रीवा विलोहिताः तेकागुं सहस्रयोजने वदन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनः तेकागुं सहस्रयोजने वदन्वानि तन्मसि ये पथां पतिरक्षय ऐलवृता आयुरुधः तेकागुं सहस्रयोजने वदन्वानि तन्मसि ये तीर्थानि प्रचरन्ति सृकाहस्तानि खङ्गिणः तेकागुं सहस्रयोजने वदन्वानि तन्मसि येन्ये कोविदन्ति पात्रे कुपिबतो जनान्न तेकागुं सहस्रयोजने वदन्वानि तन्मसि जयेतावन्तश्च भूयागुं सदिशो रुद्रावितस्थिरे। तेखागुं सहस्रयोजने पदन्वानि तन्मसि। नमोऽस्तु रुद्रेभ्यो जे दिविजेखां परिखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मोजस्त्वनो द्वेषितमेकाञ्जं वेदद्मः। नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जे कां वातैकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मोजस्त्वनो द्वेषितमेकाञ्जं वेदद्मः। नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां ये कामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्दिग्मोजस्त्वनो द्वेषितमेकाञ्जं।